अद्य बालाः वृष्टौ आनन्देन क्रीडितवन्तः। त्वम् अधुनापि गृहपाठं न कृतवान्? श्री अनन्तपद्मनाभ स्वामी मंदिरस्य अधः निगुडः निधिः अस्ति। माता पुत्र्याः ललाटे आर्द्रं करवस्त्रं स्थापयति, यतः तस्याः ज्वरः अस्ति। एषः दीर्घः मार्गः कुत्र गच्छति? वैष्णोदेवी मंदिरं त्रिकूट पर्वतां उपरि अस्ति। सः तुष्णीम् उपविश्य ध्यानं करोति। गंगायां कोऽपि एकवारं स्नानं करोति, सः श्री विष्णोः वैकुंठं प्राप्स्यति इति जनाः मन्यते। जटायुः श्रीरामं कथयति यत् सः सीतादेवीं रावणात् रक्षितुं न शक्तवान्। तुलसी मातरं परितः रंगवल्ली अलंकृता अस्ति। वृष्टिः भवति, अतः कुक्कुटा तस्याः शावकान् स्वपक्षै रक्षयति। यद्यपि लक्ष्मणः सीतां रेखां लंघनं कर्तुं निषेधं कृतवान्, तथापि सा कृतवती। तरुणं सचिनं पश्यन्तः सर्वे वदन्ति स्म यत् सः निश्चयेन अतीव महान् क्रिकेट क्रीडकः भविष्यति, तथैव अभवत्। मार्गम् उपयतः बहवः उन्नताः नारिकेलवृक्षाः सन्ति। कृष्णः मात्रा सह तेनोः दुग्धं याचते। मन्दिरं निकषा बहवः आपणाः सन्ति। माता इव कापि न पोषयति।